अथ चतुश्चत्वारिंशः सर्गः। तथा तु तं समादिश्य भ्रातरं रघुनन्दनः भवन्दासिं महातेजा जाम्बूनदमयत्सुरं ततस्त्रिविनतं चापमादायात्मविभूषणम् आपत्य च कलापौ द्वौ जगामोदग्रविक्रमः। तं वञ्चयानो राजेन्द्रमापतन्तं निरीक्ष्य वै बभूवान्तर्हितास्त्रा सात्पुनः संदर्शनी भवतु भक्तासिद्धनुराधाय प्रतुद्रावयतो मृगः। तं स्म पश्यति रूपेण द्योतमानमिवाग्रतः अवीक्ष्यावीक्ष धावन्तं धनुष्पाणिर्महावने अतिवृत्तमिषोः पातालो भवभयानं कदाचन शङ्कितं तु समुद्भ्रान्तमुत्पतन्तमिवाम्बरे दृश्यमानमदृश्यं च वनोद्देशेषु केषुचित् चिन्नाभ्रैरिव संवीतं शारदं चन्द्रमण्डलम् मुहूर्तादेव ददृशि मुहुर्द्रूरात् प्रकाशते दर्शनादेव सोपाकर्षत राघवं सुदूरमाश्रमस्यास्य मारीचो मृगतां गतः आसीत् क्रुद्धस्तु काकुत्स्थो विवसस्तेन मोहितः अथावतस्ते शुश्रान्तश्चायामाश्रित्य सद्वले सतमुन्मादयामास मृगरूपो निशाचरः मृगैः परिवृतो वनैरदूरत् प्रत्यदृश्यत ग्रहीतु कामं दृष्ट्वैनं पुनरेवाप्यधावत तत्क्षणादेव सन्त्रासात् पुनरन्तर्हितो भवतु पुनरेव ततो दूराद् वृक्षषण्डार्विनिस्पृतं दृष्ट्वा रामो महातेजास्तं हन्तुं कृतनिश्चयः भूयस्तु शरमुद्धृत्य कुपितस्तत्र राघवः सूर्यरश्मिप्रतीकाशं ज्वलन्तमरिमर्दनः सन्धाय सुदृढे चापे विकृष्य बलवद्बली तमेव मृगमुद्दिश्य स्वसन्तमिव पन्नगं मुमोचज्वलन्तं दीप्तमस्त्रं ब्रह्मविनिर्मितं शरीरं मृगरूपस्य विनिर्भित्य शिरोत्तमः मारीचस्यैव हृदयं बिभेदाशनिसन्निभः तालमात्रमधोत्प्लुत्य न्यपतः ससरातुरः विनदन् भैरवं नादं धरण्यामल्पजीवितः म्रियमाणस्तु मारीचो जहूतां कृत्रिमां तनुं स्मृत्वा तद्वचनं रक्षो दद्यौकेन तु लक्ष्मणम् इह प्रस्तापये सीतासून्येतां रावणो हरेतु सप्राप्तकालमग्नाय चकार तं ततः स्वनं सदृशं राघवस्येहासीते लक्ष्मणेति च तेन मर्मणि निर्विद्धं शरेणानुपमेन हि मृगरूपं तु तत्यक्त्वा राक्षसं रूपमास्थितः चक्रे सुमहाकायं मारीचो जीवितं त्यजन् तं दृष्ट्वा पतितं भूमौ राक्षसं भीमदर्शनं रामो रुधिरसिक्ताङ्गं चेष्टमानं महीतले जगाम मनसा सीतां लक्ष्मणस्य वचः स्मरन् मारीचस्य तु मायैषा पूर्वोक्तं लक्ष्मणेन तु तत्तथा ह्यभवश्चाद्य मारीचोऽयं मया हतः हासीते लक्ष्मणेत्येवमाकृष्य च महास्वरं ममार राक्षसः सोऽयं श्रुत्वा सीता कथं भवेत् लक्ष्मणश्च सुमहाबाहुः
कामवस्थां गमिष्यति इति सञ्चिन्त्य धर्मात्मा रामो कृष्टतनूरुहः तत्र रामं भयं तीव्रमाविवेश विषादजं राक्षसं मृगरूपं तं हत्वा श्रुत्वा च तत्स्वरं निहत्य पृषतं चान्यं मांसमादाय राघवः त्वरमाणो जनस्थानं ससाराभिमुखस्तथा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 44 सर्गः।